अध एकादशोऽध्यायः। ऋषय ऊजुः कोऽसौ पूरुरवा राजा कोर्वशी देवकन्यगा कथं कष्टं च सम्प्राप्तं तेन राज्ञा महात्मना सर्वं कथानकं ब्रूहि लोमहर्षणजाधुना श्रोतुकामा वयं सर्वे त्वन्मुखाब्जच्छुदं रसम् अमृतादभिमिष्टा ते वाणी सुधा रसात्मिका न तृप्यामो वयं सर्वे सुदया च यदामराः। सूत उवाच शृण्वध्वं मुनयः सर्वे कथां दिव्यां मनोरमां वक्ष्याम्यहं यदा बुद्ध्या श्रुतां व्यासवरोत्तमात्। गुरोस्तुदयिता भार्या तारा नामेदि विश्रुता रूपयौवनयुक्ता सा चार्वङ्गी मदविह्वला गदैकदा विदोर्धामा यजमानस्य भामिनी दृष्ट्वा च शशिनात्यर्थं रूपयौवनशालिनी कामातुरस्तदा जाद शशि शशिमुखीं प्रति सा विवीक्ष्य विदुं कामं जादा मदनपीडिता तावन्योनं प्रेमयुक्तौ स्मरार्तौ च बभूवतुः तारा शशीमदोन्मत्तौ कामबाणप्रपीडितौ रेमाते मदमत्तौ तौ परस्परस्पृहान्वितौ दिनानि कदिचित्तत्र जातानि रममाणयोः बृहस्पतिस्तु दुःखार्तस्तारामानयितुं गृहं प्रेषयामास शिष्यं तु नायाता स विवशीकृता पुनः पुनर्यदा शिष्यं परावर्तत चन्द्रमाका बृहस्पतिस्तदा क्रुद्धो जगाम स्वयमेव हि गत्वा सोमगृहं तत्र वाचस्पतिरुदारधीः उवाच शशिनं क्रुद्धः स्मयमानं मदान्विदं किं कृतं किल शीतांशो कर्मधर्मविगर्हितं रक्षिता मम भार्येयं सुन्दरी केन हेतुना तव देव गुरुश्चाकं यजमानोऽसि सर्वथा गुरुभार्या कथं मूढ भुङ्क्ता रक्षिताथवा ब्रह्महा हेमहारी च सुरापो गुरुतल्पगः महापादकिनो ह्येते तत्संसर्गी च पञ्चमः महापादकयुक्तस्त्वं दुराचारोऽधिगर्हितः न देवसदनार्होऽसि यदि भुङ्क्ते यमङ्गनाम् मुञ्चे मामसितापाङ्गीं नयामि सदनं मम नो चेद्वक्ष्यामि दृष्टात्मन् गुरुदारापकारिणम् इत्येवं भाषमाणं तमुवाच रोहिणीपतिः गुरुं क्रोधसमायुक्तं कान्ताविरहदुःखितम् इन्दुरुवाच क्रोधाते तु दुरादाद्या ब्रह्मा ब्राह्मणा क्रोधवर्जिताः पूजार्हा धर्मशास्त्रज्ञा वर्जनीयास्तदोऽन्यथा आगमिष्यति सा कामं गृहं ते वरवर्णिनी अत्रैव संस्थिता बाला का ते हानिरिनाहानक इच्छया संस्थिता चात्र सुखकामार्थिनी सिया दिनानि कदिचित् सित्वा स्वेच्छया चागमिष्यति त्वयैवोदाहृतं पूर्वं धर्मशास्त्रमदं तदा न स्त्री दुष्यति जारेण न विप्रो वेदकर्मणाम् इत्युक्तः शनिना छत्र गुरुन्दन्द्यदुःखितः जगाम स्वगृहं तूर्णं छिन्दाविष्टस्मरातुरः दिनानि कदिचित्तत्र स्मिता चिन्दारुतो गुरुः ययावदगृहं तस्य त्वरितश्चोषधि दीपतेः स्थितक्षत्रा निषिद्धोऽसौ द्वारदेशे रुषान्वितः नाजगाम शशि तत्र चुकोपाधिबृहस्पतिः अयं मे शिष्यदां यादो गुरुपत्नीं तु मातरं जग्राहबलितो धर्मी शिक्षणीयो मयाधुना उवाच वाचं कोपातु द्वारदेशस्थितो बहिः किं शेषे भवने मन्द पापाचारः सुराधम देहि मे कामिनीं शीघ्रं नो चेचापं ददाम्यहं करोमि भस्मः सानूनं न ददासि प्रियां मम
सूत उवाच क्रूराणि चैव मादीनि भाषणानि बृहस्पतेः श्रुत्वा द्विजपदि शीघ्रं निर्गतस्नदनो बहिः तमुवाजः सोमः किमिदं बहुभाषते न ते योग्यासिदापाङ्गि सर्वलक्षणं संयुतां कुरूपां च स्वसदृशीं गृहाणान्यां स्त्रियं द्विज भिक्षुकस्य गृहे योग्या नेदृशी वरवर्णिनी रति स्वसदृशे कान्ते नार्या किल निगद्यते त्वं न जानासि मन्दात्मन् कामशास्त्रविनिर्णयं यदेचं गच्छ दुर्बुद्धे नाहं दास्यामि कामिनीं यशक्यं कुरु तत्कामं न देया वरवर्णिनी कामार्थस्य च ते शापो न मां बाधितुमर्हति नाहं ददे गुरो कान्तां यच्चेचसि तदा कुरु सूत उवाच इत्युक्त शशिनाचेज्य चिन्तामावरुषान्विदः जगाम तरसा सद्म क्रोधयुक्तः शचीपतेः दृष्ट्वा शतक्रदुस्तत्र गुरुं दुःखातुरं सिदं पादार्क्या च मनीयाद्यैः पूजयित्वा सुसंस्थितः पप्रच्छ परमोदार तं तदावस्थितं गुरुं का चिन्ता ते महाभाग शोकार्तोऽसि महामुने केनापामानि दासोऽसि त्वं मम राज्यगुरुश्च मे त्वदनीनमदं सर्वं सैन्यं लोकाधिपैसख ब्रह्मा विष्णुस्तदा शम्भुर्ये चान्ये देव सत्तमाः करिष्यन्ति च साहाय्यं काचिन्दावद साम्प्रतं गुरुरुवाच शशिनोपहृता भार्या तारा मम सुलोचना न ददाति स दुष्टात्मा प्रार्थितोऽपि पुनः पुनः किं करोमि सुरेशान त्वमेव शरणं मम साहाय्यं कुरु देवेश दुःखितोऽस्मि शतक्रतो इन्द्ररुवाच मा शोकं कुरु धर्मज्ञ दासोऽस्मि तव सुव्रता आनयिष्याम्यहं नूनं भार्या तव महामदे प्रेषिते चेन्मये दूते न दास्यति मदाकुलः तदो युद्धं करिष्यामि देवसैन्यै समावृतः इत्याश्वास्य गुरुं चक्रो दूत शशिकुलोकं तु त्वरितः सुविचक्षणः उवाच वचनेनैव वचनं रोहिणीपतिं प्रेषितोऽहं महाभाग शक्रेण त्वां विवक्षया कदिदं पुरभूणा यच्च तद्ब्रमीमि महामते धर्माज्ञोऽसि महाभाग नीतिं जाम्नासि सुव्रता अति अत्रिप्रीता ते धर्मात्मा न निन्द्यं कर्तुमर्हसि भार्या रक्ष्या सर्वभूतैर्यदा शक्तिः यदन्द्रितैः तदर्थे कलहः कामं भविदा नात्र संशयः यदा तव तदा तस्य यत्नस्याधाररक्षणे आत्मावत् सर्वभूतानि चिन्तयत्वं सुधानिधे 28 संख्यास्ते कामिन्यो वजक्षदा शुभाः गुरुपत्नीं कथं भोक्तुं त्वमिच्छसि सुधानिधे स्वर्गे सदा वसन्त्योता मेनकाद्या मनोरमा भुङ्क्ष्वता स्वेच्छया कामं मुञ्चपत्नीं गुरोरपि ईश्वरा यदि कुर्वन्ति जुगुप्सितमहन्तया अग्नास्तदनुवर्तन्ते तदा धर्मक्षयो भवेत् तस्मा मुञ्ज महाभाग गुरो पत्नीं मनोरमां कलहस्तिन्मिमत्तोद्य सुराणां न भवेद्यथा सूत उवाच सोमशक्रवचत् श्रुत्वा किञ्चित् क्रोधसमाकुलः भङ्ग्या प्रतिवच प्राह शक्रदूतं तदा शशि गुरुरुवाच धर्मज्ञोऽसि महाबाहो देवानामदिव स्वयं पुरोधाभिचतेत् अतादृक् युवयो सदृशीमतीः पुरोपदेशे कुलशाखा भवन्ति बहवो जनाः दुर्लभस्तु स्वयं कर्ता प्राप्ते कर्मणि सर्वदा बाहस्पत्यं प्रणीतं च शास्त्रं गृह्णन्ति मानवाः को विरोधोऽत्र देवेश कामयानां भजन् स्त्रियं स्वकीयं बलिनां सर्वं दुर्बलानां न किञ्चन स्वीया च परकीया च ब्रह्मोऽयं मन्दचेतसां तारामय्यनुरक्ता च यदा नदु तदा गुरौ अनुरक्ता कथं त्याजा धर्मदो न्यायदस्तदा गृहावस्तु रक्तायां विरक्तायां कथं भवेत् विरक्तेयं यदा जाता चगमेनुजकामिनीं न दास्यायं वरारोहां गच्छदूतवद स्वयं ईश्वरोऽसि सहस्राक्ष यदिच्छसि कुरुष्वत सूत उवाच इत्युक्तः शशिना दूतः प्रियया शक्रसन्निधिम् इन्द्राया चष्ट तत्सर्वं यदुक्तं शीतरश्मिना
तुराषाडभिधत्रुक्त्वा क्रोधयुक्तो बभूवः सेनोद्योगं तदा चक्रे सखायार्थं गुरोर्विभुः शुक्रस्तु विग्रहं श्रुत्वा गुरुद्वेषा तयो ययौ मा ददस्वेदी तं वाक्यम् उवाच शशिनं प्रति साहाय्यं ते करिष्यामि मन्द्रशक्तिर्महामदे भविदा यदि सङ्ग्राम तव चेद्रेण मारिष शङ्करस्तु तदा कर्ण्य गुरुधाराभिवर्षणं गुरुशत्रुं भृगुं मत्वा साहाय्यम् अकरोदता सङ्ग्रामस्तु तदा व्यक्तो देवदानवयोर्धृतं बहूनि तत्र वर्षाणि तारकासुरवत् किल देवसुरकृतं युद्धं दृष्ट्वा तत्र पितामहः हंसारूढो जगमाशु तं देशं क्लेशशान्तये रागापदीं तदा प्राह मुञ्ज भार्यां गुरोरिति नो चेद्विष्णुं समाहूय करिष्यामि तु संशयं भृगुं निवारयामास ब्रह्मोलोकपितामहः किमन्यायम् अतिर्जाता सङ्गदोषान् महाहमे निषेधयामास ततो भृगुस्तं चौषधीपदिं मुञ्ज भार्यां गुरोर्पित्रां प्रेषितां प्रसिदस्तव सूत उवाच द्विजचास्तु तच्छ्रुत्वा भृगोर्वचनमद्भुतं ददौ च प्रियां भार्यां गुरोर्भर्गर्भवतीं भवं प्राप्यो कान्तां गुरुहृष्टः स्वगृहं मुदिदा ययौ तदो देवास्तदो दैत्यो यसु स्वान् गृहान् पतिः ब्रह्मा स्वधनं प्राप्तः कैलासं चाभिशङ्करः बृहस्पतिस्तु सन्तुष्ट प्राप्य भार्यां मनोरमां तदक्कलेन कालेन कियदा तारासुदसुदं शुभं सुदिने शुभनक्षत्रे तारापतिः समङ्गुणैः दृष्ट्वा पुत्रं गुरुजातं चकार विधिपूर्वकं जातकर्मादिकं सर्वं प्रकृष्टानदनात्मनां श्रुतं चन्द्रमसा जन्म पुत्रस्य मुनिसत्तमा दूतं च प्रेषयामास गुरुं प्रति महामदी न चायं तव पुत्रोऽसि मम वीर्यसमुद्भवः कथं त्वं कृतवान् कामं जातकर्मादिकं विदं तत्र च वचनं तस्य सुतस्य च बृहस्पतिः उवाच मम पुत्रो मे सदृश्यो नात्र संशयं पुनर्विवाद संजातो मिलिता देवदानवाः युद्धार्थमागतास्तोषां समाजः समजातदा तत्रागतः स्वयं ब्रह्मा शान्तिकामः प्रजापतिः निवारयामास मुखे संस्थितान् युद्धदुर्धर्मान् तारा प्रपच्च धर्मार्था कस्यायं तनयः शुभे सत्यं वद वराहो हे यदा क्लेशपशावमि तमुवाजासिदापाङ्गी लज्जमानाप्यदो मुखी चन्द्रस्येदि शनैर्नर जगामवरवर्णिनि जग्राहतं सुदं सोम प्रहृष्टानन्दरात्मना नामचक्रे बुध इति जगाम स्वगृहं पुनः ययौ ब्रह्मा स्वगं धाम सर्वे देवा सवासवाः यदागतं यदं सर्वे सर्वश प्रेक्षकैर्जनैः कदिदेयं बुधोत्पत्तिर्गुरुक्षेत्रे च सौमदः यादाश्रुदा मया पूर्वं व्यासा सत्यवती सुधात् इति श्रीदेवी भागवते प्रथमस्कन्धे एकादशोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।